वेल्कं टु दैवास् दैविकं श्रीनृसिंहकवचं प्रह्लादकृतं नृसिंहकवचं वक्ष्ये प्रह्लादेनूदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृत्तास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्राधीसुरमौलिस्तस्पुरन्माणिक्यदीप्तिभिः विराजितपधद्वन्ध्वं शङ्खचक्रादिहेत्तिभिः घरुत्मता सविनयं स्तूयमानं मुधान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पटे नृसिंहोमे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः पालं मे रक्षदुध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोच्चनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासा मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिबः पातु नृसिंहोरसनां मम वक्त्रं पातु सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूभरनान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं साध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारनः नाभिं मे पातु स्वनाभि नृहरिस्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयःकट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरू मनोभवः पातु जानुनी नररूपदृक् जङ्घे पातु धराबार हर्ता योऽसौ नृकेसरी सुरराजप्रतः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षापुरुषः पातु मे महोग्रः पूर्वतः पातु महावीराग्रजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुकः नृसिंहः पातु वायव्यां सौम्याम्भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पटेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्य संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी विजयीभवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं भूर्जे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुःकर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पटे नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशच्च सहस्राणि पटे चुद्धात्मनाम् नृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रनं तिलकं विन्यसेध्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्रय च प्राशयेद्यो नरो मन्त्रम् नृसिंहद्यानमाचरेत् तस्य रोगः प्रनश्यन्ति ये च स्युः कुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु सत्तच्चाप्नोत्य गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोडयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुविधितिजं क्षेपयन्तं क्षिपन्तं ग्रन्थन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तम् वीक्षन्तं गूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनृसिंहकवचम्